ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच। किमेकम् दैवतम् लोके किं वाप्येकम् परागणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत्। ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम्। पवित्राणाम् पवित्रं यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशूद्भवो बीजम् शक्तिर्देवकिनन्दनः। त्रिसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते। विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्यान्तम् नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकम्। शार्ङ्गधन्वा गदाधर इत्यस्त्रम्। रथाङ्गपाणिरक्षोभ्य इति नेत्रम्। त्रिसामासामगः सामेति कवचम्। आनन्दम् परब्रह्मेति योनिः। ऋतुः सुदर्शनः काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। ध्यानम्। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्विगदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वासोजमब्धिः अन्तस्थं यस्य विश्वम् सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रम् रम्रम्यते तम् त्रिभुवनवपुषम् विष्णुमीशम् नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्ध्यानगम्यम् वन्दे विष्णुम् भवभजहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेजवासम् श्रीवत्साङ्गम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकागताक्षम् विष्णुम् वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम्। छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये। ॐ विश्वम् विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धामपवित्रम् मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेजात्मा सर्वयोगविनिःसृतः। वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वजो निःशुचिश्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः। भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेजात्मा महाद्रिधृक्। महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधम् जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणम् कारणम् कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः प्रमाणम् बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रम् सताङ्गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरोजितक्रोधो वीरबाहुर्विदारणः। स्वापनस्ववशो व्यापी नैकात्मानैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमः पुरुजित्पुरुसत्तमः। विनयो जयः सत्यसन्धो दाशार्हः सात्वताम्पतिः। जीवो विनगिता साक्षी मुकुन्दोमितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः। त्रिसामासामगः साम निर्वाणम् भेषजम् भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशजः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा सङ्क्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम् वरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः। कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामीकान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुःश्रेष्ठः सन्निवासः सुजामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एकोनैकः स वः कः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषोद्युदिधरः सर्वशस्त्रभृताम् वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्धनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भजगृद्भजनाशनः। अनिर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान्। अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होऽर्हः प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः। सनात्सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्ति कृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः। शब्दादिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम् वरः। विद्वत्तमो वीतभजः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः। तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनिस्वयम् जातो वैखानः सामगायनः। देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नम इति। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु ॐ नम इति। ॐ इतीदम् कीर्तनीयस्य केशवस्य महात्मनः। नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम्। य इदम् शृणुयान्नित्यम् यश्चापि परिकीर्तयेत्। नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयाद्धर्ममर्थार्थी चार्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः। सहस्रम् वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत्। यशः प्राप्नोति विपुलम् याति प्राधान्यमेव च। अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति। भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानामशुभम् विद्यते क्वचित्। जन्म मृत्युजरा व्याधिभयम् नैवोपजायते। इमम् स्तवमधीयानः श्रद्धा भक्तिसमन्वितः। युज्येतात्मसुखक्षान्तिः श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे। द्यौः स चन्द्रार्कनक्षत्राखन्दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वम् स यक्षोरगराक्षसम्। जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम्। इन्द्रियाणि मनो बुद्धिः सत्त्वम् तेजो बलम् धृतिः। वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमम् परिकल्पते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमम् चेदम् जगन्नारायणोद्भवम्। योगो ज्ञानम् तथा साङ्ख्यम् विद्याः शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात्। एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः। त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमम् स्तवम् भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुम् सुखानि च। विश्वेश्वरमजम् देवम् जगतः प्रभुरव्ययम्। भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम्। न ते यान्ति पराभवमोन्नम इति। अर्जुन उवाच। पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा। भक्तानामनुरक्तानाम् त्राता भव जनार्दन। श्रीभगवानुवाच। यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। स्तुत एव न संशय ओन्नम इति। व्यास उवाच। वासनाद्वासुदेवस्य वासितम् भुवनत्रयम्। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ओन्नम इति। पार्वत्युवाच। केनोपायेन लघुना विष्णोर्नाम सहस्रकम्। पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम नाम वरानन ओन्नम इति। ब्रह्मोवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नम ओन्नम इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायणशब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलम् परस्मै नारायणायेति समर्पयामि। स्फुरत्सहस्रारशिखातितीव्रम् सुदर्शनम् भास्करकोटितुल्यम् सुरद्विषाम् प्राणविनाशि विष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तम् पाञ्चजन्यम् शशिकोटिशुभ्रम् शङ्खम् सदाहम् शरणम् प्रपद्ये। हिरण्मयीम् मेरुसमानसाराम् कौमोदकीम् दैत्यकुलैकहन्त्रीम् वैकुण्ठवामाग्रकराभिमृष्टाम् गदाम् सदाहम् शरणम् प्रपद्ये। रक्षोऽसुराणाम् कठिनोग्रकण्ठच्छेदक्षरच्छोणितदिग्धधारम् तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गम् सदाहम् शरणम् प्रपद्ये। यज्ञानिनादश्रवणात्सुराणाम् चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याश निबाणवर्षी शार्ङ्गम् सदाहम् शरणम् प्रपद्ये। इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेद्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदम् पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः इन्दीवरदळश्यामो माधवोर्ध्वम् गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेयामरविन्दाभो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिः निर्ऋत्याम् ज्वलनप्रभः वायव्याम् वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्याम् पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्याम् दिशि मुद्गरी। हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तो पराजितः स बाह्याभ्यन्तरम् देहम् व्याप्य दामोदरस्थितः। एवम् सर्वत्र मच्छिद्रम् नाम द्वादश पञ्जरम् प्रविष्टोऽहम् न मे किञ्चिद्भयमस्ति कदाचन भयम् नास्ति कदाचन। ॐ नम इति। ॐ आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। आर्तानामार्तिहन्तारम् भीतानाम् भीतिनाशनम् द्विषताम् कालदण्डम् तम् रामचन्द्रम् नमाम्यहम्। नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेताम् रामलक्ष्मणौ। सन्नदः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यम् रामः पातु स लक्ष्मणः। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यम् सत्यम् वदाम्यहम्। अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यम् सत्यम् वदाम्यहम्। सत्यम् सत्यम् पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रम् परम् नास्ति न दैवम् केशवात्परम्। शरीरे जर्जरीभूते व्याधिग्रस्ते कळेबरे औषधम् जाह्नवीतोऽयम् वैद्यो नारायणो हरिः। आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकम् सुनिष्पन्नम् ध्येयो नारायणो हरिः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। वन्दे पद्मकराम् प्रसन्नवदनाम् सौभाग्यदाम् भाग्यदाम् हस्ताभ्यामभयप्रदाम् मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्कपद्मनिधिभिर्युक्ताम् सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतराम् शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। प्रकृतिम् विकृतिम् विद्याम् सर्वभूतहितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिकाम्। वाचम् पद्मालयाम् पद्माम् शुचिम् स्वाहाम् स्वधाम् सुधाम् धन्याम् हिरण्मयीम् लक्ष्मीम् नित्यपुष्टाम् विभावरीम्। अदितिम् च दितिम् दीप्ताम् वसुधाम् वसुधारिणीम् नमामि कमलाम् कान्ताम् क्षमाम् क्षीरोदसम्भवाम्। अनुग्रहप्रदाम् बुद्धिमनघाम् हरिवल्लभाम् अशोकामृताम् दीप्ताम् लोकशोकविनाशिनीम्। नमामि धर्मनिलयाम् करुणाम् लोकमातरम्। पद्मप्रियाम् पद्महस्ताम् पद्माक्षीम् पद्मसुन्दरीम्। पद्मोद्भवाम् पद्ममुखीम् पद्मनाभप्रियाम् रमाम्। पद्ममालाधराम् देवीम् पद्मिनीम् पद्मगन्धिनीम्। पुण्यगन्धाम् सुप्रसन्नाम् प्रसादाभिमुखीम् प्रभाम्। नमामि चन्द्रवदनाम् चन्द्राम् चन्द्रसहोदरीम्। चतुर्भुजाम् चन्द्ररूपाम् इन्दिराम् इन्दुशीतलाम्। आह्लादजननीम् पुष्टिम् शिवाम् शिवकरीम् सतीम्। विमलाम् विश्वजननीम् तुष्टिम् दारिद्र्यनाशिनीम्। प्रीतिपुष्करिणीम् शान्ताम् शुक्लमाल्याम्बराम् श्रियम्। भास्करीम् बिल्वनिलयाम् वरारोहाम् यशस्विनीम्। वसुन्धरामुदाराङ्गाम् हरिणीम् हेममालिनीम्। धनधान्यकरीम् सिद्धिम् स्त्रैण सौम्याम् शुभप्रदाम्। नृपवेश्मगतानन्दाम् वरलक्ष्मीम् वसुप्रदाम्। शुभाम् हिरण्यप्राकाराम् समुद्रतनयाम् जयाम्। नमामि मङ्गलाम् देवीम् विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणसमाश्रिताम्। दारिद्र्यध्वंसिनीम् देवीम् सर्वोपद्रववारिणीम्। नवदुर्गाम् महाकाळीम् ब्रह्मविष्णुशिवात्मिकाम्। त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम्। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम्। दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम्। श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम्। त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी। श्रीविष्णुहृत्कमलवासिनि विश्वमातः। क्षीरोदजे कमलकोमलगर्भगौरी। लक्ष्मी प्रसीद सततम् नमताम् शरण्ये। त्रिकालम् यो जपेद्विद्वान् षण्मासम् विजितेन्द्रियः। दारिद्र्यध्वंसनम् कृत्वा सर्वमाप्नोति यत्नतः। देवि नाम सहस्रेषु पुण्यमष्टोत्तरम् शतम्। येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतम् धीमान् पठेद्वत्सरमात्रकम्। अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनम् नाम स्तोत्रमम्बा परम् शतम्। येन श्रियम् अवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगानस्याः सायुज्यमाप्नुयात्। प्रातःकाले पठेन्नित्यम् सर्वदुःखोपशान्तये। पठंस्तु चिन्तयेद्देवीम् सर्वाभरणभूषिताम्।